स्वामी त्रिगुणातीतानन्दपञ्चकम् आविर्भूतैहाद्यदेव शरणे श्रीरामकृष्णाभिधे ये ये तस्य सहायकाः प्रियवरा लब्ध्वा जनिं भारते अज्ञानन्दजनान् भवार्णव भयादुद्धृत्य देवं गता स्तेषामन्यत स्वमद्य भगवन् किञ्चित् किल स्तूयसे सर्वापि स्तुतिरेति शीलगुणा गां स्त्रैगुण्यहीने क्व सा त्वं तावत् प्रतितः चितौ त्रिगुणातीतभिदां धारयन् क्षन्तव्यस्तदपीह दोषनिबहो यत् वाच्यतां क्राम्यति व्यक्तं वै कथितं महिम्रचरणे पुष्येन नाम्ना तथा ईषु कृष्टमहांस्तथापि मनुजैस्तेभ्योऽति विद्धः कृशैः श्रीरामो भगवान् प्रजाप्रियहितः सीताविहीनस्ततः श्रीकृष्णोऽपि जनान् विवर्धयनतो विद्धः पदा स्वं जहौ त्वं लोकप्रियमङ्गलार्थकृतिमान् प्राणान् हासीर्निजान् इत्थं स्वार्थविसर्जनेन सुजना सर्वेषु कालेष्वसून् हस्यास्या व्यजहुर्न लिख्यतैः क्वापीतिहासे सदा यद्यप्येतदपेक्षन्ते किमपि नो त्यक्ता किला पारगाः कर्तव्यं तदपीति वृत्तलिखनं ह्यस्माकमेकं परम् आदेशात् कृतसम्मतिर्यति विवेकानन्दवर्यात्मनः पाश्चात्यं गतवान् भवानुपनिषद् व्याख्यानहेतोर्महान् श्रद्धा सीच नृणां यथोचितविदां तद्देशनिष्ठाभृतां त्वत्पादाब्जसमर्चनेन निरता धन्या भवामो वयम् इति ब्रह्मचारिमेधाचितन्यविरचितं स्वामी त्रिगुणातीतानन्दपञ्चकं सम्पूर्णं प्रणाममन्त्रः कर्मिणां च वरिष्ठाय जीवसेवाव्रताय च त्रिगुणाय नमस्तुभ्यं गुणत्रयमुपेक्षिणे।